ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रय विभागयोगः। श्री भगवानुवाच, परं भूय प्रवक्ष्यामि ज्ञानानाञ्ज्ञानमुत्तमम्, यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदञ्ज्ञानमुपाश्रित्य मम साधर्म्यमागताः, सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं, संभवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः, तासां ब्रह्ममहद्योनिः अहं बीजप्रदः पिता। सत्त्वं रजस्तमैति गुणाः प्रकृतिसम्भवाः, निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वनिर्मलत्वात् प्रकाशकमनाय नामयम्, सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजोरागात्मगौ कौ विद्धि तृष्णासङ्गसमुद्भवम्, तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनाम्। तमस्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिनाम्, प्रमादालस्य निद्राभिः तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत, ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत, रजस्सत्त्वन्तमश्चैव तमस्तत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते, ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभः वृत्त्यारम्भः कर्मणामशमस्पृहा, रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च, तमस्येतानि जायन्ते विवृद्धे कुरुनन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलययाति देहभृत्, तदोत्तमविदाल्लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते, तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं, रजसस्तु फलं दुःखं अज्ञानं तपस्तमसः फलम्। सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च, प्रमादमोहौ तमसः भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः, मध्ये तिष्ठन्ति राजसाः, जघन्यगुणवृत्तिस्थाः
अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैलिंग स्त्रीन् गुणानेतान् अतीतो भवति प्रभो इमाचारः कथञ्चैतान् स्त्रीन् गुणानति वर्तते श्री भगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीत स उच्यते मां च योग्यविचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः ॐ सर्वां श्रीकृष्ण